एतदेश प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यं सर्वमानवाः दृल्हाचिद्या वनस्पतीन् क्षमया दधर्ष्योजसा यत्ते आभ्रस्य विद्युतो दिवो वर्षन्ति वष्टयः। अन्नात् भवन्ति भूतानि पर्जन्यदन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः। आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्न आगहि तमांसा सृजवर्चसा। अग्निदूतवृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम्। अग्निदूतवृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्पतिं हव्यवाहं पुरुप्रियम्। यतावायुं समाश्रित्य वर्तन्ते सर्वजन्तवाः तदा गृहस्तमाश्रित्य वर्तन्ते सर्वाश्रमाः। वायो शुक्रो अयामिते मध्वो अग्रं दिवेष्टिषु आयाहि सोमपीठये स्पार्हो देव्नियुद्वता। ब्रतो ये हविंषि ये श्रोत्या विब्रतो ये मनुष्या द्यावत् पृथिविभवतं ये श्रोणे तेनो मुञ्चतमां वासा। स्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्ष्यं युद्यावे हवींषि सूरीश्वरा। भूमिमङ्गलम् भूमिमङ्गलम् उदकमङ्गलम् उदकमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगदमङ्गलम् जगदमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदकमङ्गलम् अग्निमङ्गलम्
मंगलम वायु मंगलम गगन मंगलम सूर्य मंगलम चंद्र मंगलम जीव मंगलम जगत मंगलम देह मंगलम मनो मंगलम आत्म मंगलम सर्व मंगलम भवतु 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 सर्व मंगलम भवतु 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 सर्व मंगलम भवतु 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 च श्रोत्र जिह्वे न च ग्राण नेत्रे न च व्योम भूमेर्न तेजो न वायु चिदानंद रूपा शिवोहम शिवोहम चिदानंद रूपा शिवोहम शिवोहम चिदानंद रूपा शिवोहम शिवोहम न मे द्वेष राघव न मे लोभ मोह वै मधो नैव मात्सर्य भावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्द रूपा शिवोहम शिवोहम चिदानन्द रूपा शिवोहम शिवोहम चिदानन्द रूपा शिवोहम शिवोहम न पुण्यं न पापं न सौख्यं न दुःखम् मंत्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्द रूपा शिवोहम शिवोहम चिदानन्द